स्वभक्ताभीष्टदानाय समुपात्तदशाकृतेः योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। आचार्यः पवनोऽस्माकम् आचार्याणी च भारती देवो नारायणः श्रीशः देवी मङ्गलदेवता तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಮಹರ್ಷಿ ಸಂದೀಪನಿ ವೇದ ವಿದ್ಯಾ ಪ್ರತಿಷ್ಠಾನತಃ ಪ್ರಾಯೋಜಿತ ಇಯಂ ಪ್ರವಚನ ಮಾಲಿಕಾ ವೇದ ವಿಜ್ಞಾನ ವಿಷಯೇ ಶತಂ ತತ್ರ ಪ್ರವಚನಾನಿ ಭವಿಷ್ಯಂತಿ. ತತ್ರ ಏಕಾದಶತಮಂ ಇದಂ ಪ್ರವಚನಂ ಮದೀಯಂ ಭವತಿ ಇತಿ ತದರ್ಥಂ ಮಹ್ಯಂ ಅವಕಾಶಂ ಕಲ್ಪಿತವಂತಹ ಅಸ್ಮಾಕಂ ಮಾನ್ಯಾಃ ಸಂಸ್ಕೃತಪರಿಷದಃ ನಿದೇಶಕಾಃ ಆಚಾರ್ಯಾಃ ನೀಲಕಂಠಂ ಮಹಾಭಾಗಾಃ ತೇಭ್ಯಃ ಆದೌ ಅಹಂ ಕೃತಜ್ಞತಾಪುರಸ್ಸರಂ ಪ್ರಣಾಮಾನ್ ಸಮರ್ಪಯಾಮಿ. एवं आयोजकाः संतोष कुमार जोशी महाभागाः तथा अन्ये परिषदः विद्वांसः अत्र सन्ति. भवतां सर्वेषामपि मदीयानि वन्दनानि समर्पयित्वा मध्वाचार्याणां वेदविषये चिन्तनं कीदृशं भवति, वेदाः नाम किं, तत्स्वरूपं किं, तत् कथं वा अस्माकं प्रमाणं भवति, उपयुक्तं भवति साधकानाम् इति अस्मिन् विषये किञ्चित् अहं प्रस्तोतुमिच्छामि. भवन्तः सर्वेपि जानन्त्येव तेषां दुःखप्रहाणाय श्रुतिरेषा प्रवर्तते इति वचनमस्ति. प्रायः सर्वेपि जीवाः, मनुष्याः, प्राणिनः सुखमेव इच्छन्ति इति तु सर्वविदितमेव, अनुभवसिद्धमपि. परन्तु न कोऽपि अस्मिन् प्रपञ्चे आत्यन्तिकं सुखम् अनुभवति. यच्च सुखम् इति भावयति अन्ततः तत् दुःखरूपेण एव परिणमति. अतः सांसारिकसुखानि यानि सन्ति तानि सर्वाणि अपि दुःखरूपाणि एव अन्ततः. एतत्तु अस्माकम् अनुभवसिद्धमेव, अत्र विवरणं नापेक्षते. तर्हि आत्यन्तिकसुखं कथं लभ्यते? सुखप्राप्त्यर्थमेव अस्माकं देहधारणं भवति. परन्तु शाश्वत सुख प्राप्त्यर्थमपि इदं शरीरं भवेत्. तर्हि तत् कथं भविष्यति इति प्रश्नः भवति. तदर्थं ऋषीणां विज्ञानिनां चिन्तनं प्रवृत्तं. ये तु स्वयं चिन्तयितुम् अशक्ताः
ते तु ये ज्ञानिनः सन्ति, ऋषयः सन्ति, विज्ञानिनः सन्ति, तेषामेव वचनम् अनुसरन्ति। सुबहुकालं तपः तप्त्वा ज्ञानिभिः किञ्चित् दृष्टं, किमपि साधनं तैः अन्विष्टं, तदेव उच्यते ज्ञानराशिः। स एव ज्ञानराशिः। कीदृशः ज्ञानराशिः इत्युक्ते श्रुतयः, वेदाः इत्यादि शब्दैः अस्माभिः व्यवह्रियते। मंत्रद्रष्टारः ऋषयः, मंत्राणां समुदायः एव वेदः इति उच्यते। मंत्रद्रष्टारः ऋषयः, तर्हि ऋषिभिः सुबहुकालं तपः तप्त्वा यत् दृष्टं तदेव वेदः वेदः इति अस्माभिः उच्यते। ते किमर्थं प्रवृत्ताः इत्युक्ते, यथा प्रयोगालये मनुष्यस्य सुखसाधनानि अथवा दुःखनिवारकाणि औषधादीनि निर्मास्यन्ते, तद्वत् ऋषयः तपसि निरताः तैः अपि किञ्चित् अन्विष्टं यत् आत्यन्तिकसुखसाधनं भवति तदेव, तदुच्यते वेदः वेदः। तेषां दुःखप्रहाणाय श्रुतिरेषा प्रवर्तते। तर्हि मनुष्याणां दुःखानि यानि सन्ति तेषां सर्वथा निवारणं शक्यते। कथं शक्यते? तदर्थं किम् अस्माभिः उपयोक्तव्यं भवति? वेदाः, वैदिकः मार्गः अस्माभिः अनुसर्तव्यः। परन्तु भारतीय दर्शनेषु वेदान् अधिकृत्य विभिन्न चिन्तनानि प्रवृत्तानि सन्ति। तत्र केचन अभिप्रयन्ति वेदेषु भागद्वयमस्ति, तत्र कर्मकाण्डः ज्ञानकाण्डः इत्यादि भेदेन। कर्मकाण्डस्तावत् केवलं यज्ञयागादि प्रयोजनाय भवति, ज्ञानकाण्डस्तावत् आध्यात्मिकचिन्तनाय भवति इति वेदेषु विभागः अस्ति इति केचन अभिप्रयन्ति। परन्तु मध्वाचार्याणाम् अयम् अभिप्रायः भवति, वेदैश्च सर्वैः अहमेव वेद्यः, वेदान्तकृत् वेदविदेव च इत्यादिकमस्ति। वेदैश्च सर्वैः इति आचार्यैः श्रीकृष्णेन, भगवता श्रीकृष्णेन उक्तम्। स्वयं कृष्णः वदति, अहम् एव वेद्यः वेदैः सर्वैः। प्रायः भवन्तः सर्वेपि जानन्त्येव, मध्वाचार्याणां सिद्धान्तः नाम भेदप्रतिपादकसिद्धान्तः इति। यद्यपि भेदः मुख्यप्रतिपाद्यं वस्तु नैव, आचार्याणां सिद्धान्ते मुख्यतया भेदः कुत्रापि न प्रतिपाद्यते। मध्वाचार्याणां यस्य कस्यापि ग्रन्थस्य मङ्गलपद्यं भवन्तः पश्यन्तु, आदौ तत्र भगवान् गुणपूर्णः, भगवान् निर्दोषः, भगवान् क्षराक्षर प्रपञ्चात् भिन्नः अन्यः विलक्षणः इति एकम् उच्यते। तदनन्तरं भगवान् सकलवेदप्रतिपाद्यः इति मुख्यं भवति। तर्हि आचार्याणां सिद्धान्ते मुख्यं तत्त्वम् एतदेव भवति, सदागमैकविज्ञेयः, सदा आगमैक
सत् आगम इत्यपि योजयितुं शक्यते। सदागमैक विज्ञेयः भगवान् समतीतक्षराक्षरः सर्वोत्तमः इत्यर्थः। क्षर अक्षराणि अक्षर पदार्थाः लोके सन्ति, तेभ्यः अत्यन्तम् उत्तमः इति, सर्वोत्तमः इति तेन प्रतिपाद्यते। नारायणं सदा वन्दे निर्दोषाशेष सद्गुण। निर्दोष अशेष सद्गुण, निर्दोषश्च असौ अशेष सद्गुणश्च। नारायणः निर्दुष्टः दोषरहितः अनन्तगुण परिपूर्णः इति च उच्यते। प्रायः एते एव शब्दाः शब्दान्तरेण अन्यत्र मङ्गलपद्येषु श्रूयन्ते, आचार्याणां मङ्गलपद्येषु। तर्हि आचार्याणां सिद्धान्ते मुख्यं तत्त्वं भवति भगवतः गुणपूर्णत्वं, भगवतः दोषदूरत्वम्, अपि च भगवतः सकलवेदप्रतिपाद्यत्वम् इति प्रधानम् एतत् अंशत्रयं भवति। एतस्य समर्थनाय अन्येपि विचाराः आगताः। कति प्रमाणानि सन्ति, किं जीवेश्वराः भिन्नाः वा अभिन्नाः वा इत्यादि विचाराः एतदनुगुणम् आगताः, एतदाश्रित्य समागताः। तर्हि भगवान् सकलवेदप्रतिपाद्यः इति मध्वाचार्याणां सिद्धान्तः भवति। तत्रापि कथं? वेदे रामायणे चैव पुराणे भारते तथा आदौ अन्ते च मध्ये च विष्णुः सर्वत्र गीयते। एवं स्वर वर्ण पद वाक्यैश्च वेदे भगवानेव प्रतिपाद्यः। तत्र वेदे तावत् स्वराः सन्ति, उदात्तस्वरः, अनुदात्तस्वरः, स्वरितस्वरः इत्यादि रीत्या स्वरभेदाः सन्ति। तत्र एकैकेन स्वरेणापि भगवानेव प्रतिपाद्यते इति मध्वाचार्याणाम् अभिप्रायः। तदेव आचार्यैः ब्रह्मसूत्र भाष्ये प्रथमाध्याये समन्वयाध्यायः इति भवति। समन्वयः नाम सर्वेपि शब्दाः भगवति समन्विताः भवन्ति, परमात्मनि समन्विताः भवन्ति। तत्र जडपदार्थवाचकशब्दः वा भवतु, चेतनपदार्थवाचकशब्दः भवतु, तत्रापि पुंवाचकशब्दाः भवन्तु, स्त्रीवाचकशब्दाः भवन्तु, सर्वेपि शब्दाः परमात्मानमेव मुख्यतः प्रतिपादयन्ति। किमर्थम् इति एतस्य मूलं किञ्चित् चिन्तयामः। प्रायः भवद्भिः सर्वैः एतत् श्रुतमस्ति इति मन्ये। तत् सृष्ट्वा तदेवानुप्राविशत् सच्चत्यच्चाभवत् इति वेदवाक्यं विद्यते। भगवान् सृष्टिकाले जीवान् सर्वानपि स्व उदरस्थान् स्रष्टुम् इच्छति, सिसृक्षा भवति तस्य। सिसृक्षया भगवान् तत्र मध्ये प्रक्रियाः बह्व्यः भवन्ति। जीवान् सर्वानपि सृजति, जीवानां भोगसाधनानि अपि सृजति। जीवान् सृजति, सर्जनं नाम किं? तेषां स्थूलशरीरदानं। जीवानां स्थूलशरीरदानमेव सर्जनं भवति। तर्हि स्थूलं शरीरं प्रयच्छति, भोगसाधनं शरीरमिदं, परन्तु भोगसाधनानि अपेक्षितानि, विषयपदार्थाः अपेक्षन्ते। अतः जडप्रपञ्चसृष्टिः। तर्हि चेतनप्रपञ्चसृष्टिः, जडप्रपञ्चसृष्टिः च कृता भगवता, परन्तु स्वतः प्रवृत्त्यशक्तत्वात् एते सर्वेपि स्वयं प्रवृत्तिं कर्तुं
असमर्थाः स्वतः एतेषां प्रवृत्तिशक्तिः नास्ति इति विचिन्त्य भगवान् तेषाम् अन्तः प्रविष्टवान् तत्सृष्ट्वा तदेव अनुप्राविशत् तदनु यथा भगवान् तत्तद्वस्तुनि तत्तदाकारेण तत्तच्छक्ति प्रबोधकः सन् प्रविष्टः भगवान् कथमस्ति पुस्तकम् इत्युक्ते पुस्तकाकारेण पुस्तके तिष्ठति आसन्दः इत्युक्ते आसन्दाकारेण आसन्दे तिष्ठति बालिका इत्युक्ते बालिका तद्रूपेण भगवान् तत्र तिष्ठति अतः ज्ञानिभिः उच्यते शुनि चैव श्वपाके च पंडिताः समदर्शिनः सर्वत्र भगवान् व्याप्तः अस्ति तदेव आचार्यैः आदौ उक्तं खलु अंतर्बहिश्च तत्सर्वं नीलकण्ठं महाभागैः उक्तम् अंतर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अंतः बहिः सर्वत्र भगवान् व्याप्य तिष्ठति किमर्थं जगद्धारकः स एव अतः भगवान् सर्वत्र सकल पदार्थेषु अंतः सन्निविष्टः किमर्थं नियमनार्थं नियमनं नाम किं तेषाम् आकारः यः अस्ति तेषां गुणाः ये सन्ति तेषां सर्वेषामपि नियामकः अथवा तत्तदाकार प्रदाता तत्तन्नामदाता इदानीम् अस्माकं वंशे काचित् पद्धतिः भवति पूर्वपूर्वतनाः अस्मदीयाः ये सन्ति तेषामेव नाम पुनः पुनः अग्रे आगच्छति वंशपरम्परायां यदि पितामहः श्रीनिवासः अस्ति पौत्रः अनन्तरं श्रीनिवासः अनन्तरम् अन्यः अनन्तरं लक्ष्मणः एवं वंशपरम्परायां कानिचित् नामानि तथैव अनुवर्तन्ते तत्र ज्येष्ठः कः कस्य तन्नाम पूर्वम् इति वयं यदि अन्वेषणं कुर्मः अन्तः एव नास्ति तस्य अस्माकं ज्ञानं तावत् प्राक् न गच्छति वस्तुतः किं जातम् इत्युक्ते वेदे एव अभिहितं तत्सृष्ट्वा तदेवानुप्राविशत् सच्चत्यच्चाभवत् नाम रूपे व्याकरवाणी इति भगवान् नाम दत्तवान् स्वीयं नाम भगवतः एव नाम तत् सः स्वयं किं तेषां वस्तूनां नामकरणम् अकरोत् अनेन शब्देन एतत् व्यवहृतं भवतु अनेन शब्देन एतत् व्यवहृतं भवतु इति सर्वाणि नामानि भगवतः भवन्ति रूपस्यापि कारणं भगवान् एव अतः अस्माकं सिद्धान्ते भगवतः गुणस्वरूपत्वम् अंगीक्रियते गुणवान् भगवान् सत्यं परन्तु गुणस्वरूपी भगवतः तद्गुणानां मध्ये भेदः एव नास्ति भगवान् एव गुणः पश्यन्तु अस्माभिः उच्यते कश्चित् महान् उदारी जनः भवति चेत् उत्तमगुणयुक्तः कश्चित् पुरुषः भवति चेत् वयं किं वदामः अरे अयं साक्षात् भगवान् एव भोः भगवान् एव साक्षात् अयं तथास्ति अयम् इति वयं कथयामः नाम गुणाः एव भगवान् गुण अतिरिक्तः कश्चित् भगवान् नास्ति एव भगवान् इत्युक्ते गुणः अतः लोके पदार्थेषु यत्र कुत्रापि गुणः गुणरहितः पदार्थः नास्त्येव सर्वत्रापि गुणाः सन्ति परन्तु तत्र विपरीतगुणाः अपि भवन्ति इति कृत्वा क्लेशः सर्वत्रापि गुणाः सन्ति भगवान् गुणरूपेण तत्र स्थित्वा तत्तद्वस्तुषु गुणान् प्रयच्छति जनयति स्वयं गुणः भगवान् गुणरूपी भगवान् तत्र स्थित्वा गुणान् जनयति प्रेरयति
अतः वेदैश्च सर्वैः अहमेव वेद्यः वेदान्तकृत् अध्यात्मविद्या इति उच्यते। वेदाः सर्वेपि अध्यात्मम् एव बोधयन्ति। यदि लौकिकः अपि अर्थः विद्यते, यदि सर्वेपि वेदाः अध्यात्ममेव बोधयन्ति, परमात्मानमेव बोधयन्ति, तर्हि अस्माकं दैनन्दिनकर्मविधानं केन भवति? वेदः नास्ति चेत् कर्मविधानं कथं भवति? कर्माणि विधीयन्ते वेदेषु। ज्योतिष्टोम स्वर्गकामः ज्योतिष्टोमेन यजेत इत्यादि स्वर्गादि फलम् उद्दिश्य ज्योतिष्टोमादि यागविधानं भवति। अहरः संध्याम् उपासीत मा हिंस्यात् सर्वा भूतानि गौः न पदा स्पृष्टव्या इत्यादि विधिवाक्यानि सन्ति। तर्हि तानि सर्वाणि अपि यदि भगवत्पराणि स्युः तर्हि लोके का गतिः? धर्म संस्थापकं किं भवति वेदं विना इति प्रश्नः जायते। सत्यं, यद्यपि धर्म संस्थापन दृष्ट्यापि वेदानाम् आपातार्थः कश्चन विद्यते एव, तदपि अङ्गीक्रियते। न केवलं वेदाः एकं लक्ष्यमुद्दिश्य प्रवृत्ताः, वेदानां लक्ष्याणि अनेकानि भवन्ति। एकमेव लक्ष्यं नास्ति, अनेकानि लक्ष्याणि सन्ति। तत्र मुख्यं लक्ष्यं भवति भगवान्, अवान्तरलक्ष्याणि भवन्ति धर्मः कर्म पापं पुण्यं स्वर्गं नरकं स्वर्गः नरकः इत्यादि रीत्या अन्येपि विषयाः तत्र प्रतिपाद्यन्ते। अतः वेदानां भगवत्परत्वे अन्यत् कथं प्रतिपाद्यते, तत्र किं प्रमाणम् इति प्रश्नः नास्ति। आचार्याः एकं वदन्ति, वेदशब्दः तेनैव ज्ञायते वेदः इति अस्ति, श्रुतिः इति अस्ति, आम्नायः इति अस्ति। एते सर्वेपि शब्दाः वेदस्य वैशिष्ट्यम् अथवा अन्य शब्देभ्यः भिन्नत्वं वेदानां ज्ञापयन्ति। वेदः श्रुतिः आम्नायः इति एते वेदश पर्याय शब्दाः भवन्ति। तर्हि एतेषां शब्दानां किं स्वारस्यमस्ति? तदर्थम् आचार्यैः स्वीयग्रन्थे उक्तं, वेदास्ते नित्यभिन्नत्वात्, वेदास्ते नित्यभिन्नत्वात् श्रुतयश्च अखिलैः श्रुतेः। वेदास्ते नित्यभिन्नत्वात्, भिन्नत्वं नाम विद्यमानत्वम् इति अर्थः। विद्यमानार्थके भिन्न शब्द निष्पत्तिः भवति। तर्हि भिन्नः इत्यस्य अर्थः कः? विद्यमानं, भिन्नं विद्यमानम् इति अर्थः। विद्यमानं नाम अस्तित्वम्। अस्तित्वं सर्वेषां पदार्थानां भवति। किं वेदानां विशेषः खलु? पुस्तकमपि अस्ति, अहमपि अस्मि, आसन्दः अपि अस्ति, वृक्षः अस्ति, पर्वतः अस्ति। अस्तित्वं विद्यमानत्वं सर्वेषां भवति। किं वेदानां वैशिष्ट्यम् इत्युक्ते, तत्र शब्दानां सर्वदा असाधारण्येन व्यपदेशाः भवन्ति इति नियमः अस्ति। व्यपदेशः नाम नामकरणं व्यवहारः असाधारण्येन भवति। नाम इदानीम् एकम् उदाहरणं ददामि। सरसिजशब्दः अस्ति। सरसिजं नाम किं? कमलम् इत्यर्थः। सरसिजं नाम कमलं।
तस्य अर्थः कः सरसिज शब्दस्य? सरसि जायते इति सरसिजम् इति सरसिज शब्दस्य अर्थः। सरसि नाम सरोवरे, जायते उत्पद्यते इति सरसिजम् इति खलु उच्यते। किं सरोवरे कमलमेव उत्पद्यते? नैव, तत्र अन्ये जलचराः अपि उत्पद्यन्ते। शैवालमपि उपरि हरितवर्णं भवति खलु जले, शैवालम् इति उच्यते। शैवालमपि तत्र उत्पद्यते। किं तत्र सरसिज शब्दप्रयोगः कुतः नास्ति? केवलं कमले एव किमर्थम् इति उक्ते सरसि बहवः पदार्थाः जायन्ते, परन्तु कमलं नाम विशिष्टं वस्तु। तस्य सौन्दर्यं विद्यते, तस्य पूजायाम् उपयोगः विद्यते इति कृत्वा महत्त्वमस्ति। स्त्रियः तेन अलङ्कुर्वन्ति स्वशरीरम् इति कृत्वा तस्य महत्त्वं विद्यते। एवम् अपि च यदि अन्यदृष्ट्या पुराणेषु अथवा कथासु यथा कमलस्य महत्त्वं यदि पश्येम, स्वयं साक्षात् भगवतः नाभिकमलं, मुखकमलम् इत्यादिकं वर्ण्यते अस्माभिः। कमलासने, कमलमुखे इत्यादि रीत्या कमलस्य महत्त्वं बहु विद्यते। अतः सरसिज शब्दः कमले एव प्रयुज्यते। असाधारणे वस्तुनि शब्दप्रयोगः। तद्वत् विद्यमानत्वम्, अस्तित्वम् एतत् सकलपदार्थेषु अपि भवति, परन्तु वेदानां विद्यमानत्वं यदस्ति तत् अत्यन्तं विलक्षणं विशिष्टं च। अतः तदेव उक्तं वेदास्ते नित्यभिन्नत्वात्। नित्या वेदाः समस्ताश्च शाश्वताः विष्णुबुद्धिगाः। सर्गे सर्गे अमुना एव एते उद्गीर्यन्ते तथैव च इति आचार्यैः तत्र स्मृतिप्रमाणं प्रदर्शितम्। वेदाः सर्वेपि नित्याः, नित्याः वेदाः नित्यभिन्नत्वात्, नित्यं विद्यमानत्वात्। परमात्मानं विहाय अन्यत् नित्यं वस्तु विद्यते इत्यत्र किं तद्वस्तु इति प्रश्नः भवति चेत् वेदः एव। अपि च क्वचित् परमात्मा वेदस्वरूप इत्येव वर्णितमस्ति। साक्षात् भगवान् वेदमयः परमात्मा। यतोहि वेदः इत्युक्ते मूर्तः कश्चन पदार्थः न भवति, अमूर्तं वस्तु। तत् ज्ञानस्वरूपं, तत् ज्ञानरूपं। तत् भगवतः ज्ञानं नाम किम्? अनंत ज्ञानं तस्य भवति। वेदराशिः तत्र विद्यते। अतः ज्ञानरूपेण सर्वदा भगवद्बुद्धिस्थिताः एते सर्वेपि वेदाः। नित्या वेदाः समस्ताश्च शाश्वताः विष्णुबुद्धिगाः। अत्र नित्यशब्दः प्रयुक्तः, अपि च शाश्वतशब्दः प्रयुक्तः। किं तत्? कः व्यत्यासः इत्युक्ते, नित्यः नाम केचन पदार्थाः नित्याः भवन्ति, परन्तु शाश्वत एकप्रकाराः न भवन्ति। तत्र विकारः जायते। इदानीं जीवमेव स्वीकुर्वन्तु। जीवः नित्यः सत्यं, स्वरूपेण सः नित्यः, परन्तु तस्य जनन मरणादिरूप विकारः तस्य भवति। तद्वत् नैव वेदाः।
वेदेषु कदापि विकारः न भवति। शश्वत् एकप्रकारेण विष्णुबुद्धौ स्थिताः इति उच्यते। भगवतः बुद्धौ शश्वत् सर्वदा एकप्रकारेण स्थिताः, नाम तत्र कदापि व्यत्यासः न भवति। अग्निमीळे पुरोहितम् इति यदस्ति तत् तथैव भवति। ईळे अग्निम् इति वा वह्निमीळे इति वा अथवा अन्यथा अन्यत् किमपि वा तत्र कदापि परिवर्तनं न भवति। शश्वत् एकप्रकारेण स्थिताः। तदर्थं नित्यभिन्नत्वात् नित्यं विद्यमानत्वात् इत्यस्य अर्थः कः? तत्र विद्यमानत्वं नित्यत्वं च वेदानां विशिष्टं भवति। अतः वेदशब्देन नित्यपदार्थाः अन्ये केऽपि न उच्यन्ते, वेदः एव उच्यते। श्रुतयश्च अखिलैः श्रुतेः। एते वेदान् वयं कथयामः व्यवहरामः। श्रुतिः श्रुतिः श्रुतयः इति कथयामः। श्रुतिः श्रुतिः इत्यस्य श्रुतत्वात् श्रुतिः, अखिलैः श्रुतत्वात्। श्रुतत्वम् अन्य शब्दानामपि अस्ति। इदानीं घण्टानादः क्रियते, सर्वेपि शृण्वन्ति, किं घण्टानादः श्रुतिः इति उच्यते वा? नैव। मया इदानीं यत् उच्यते बहवः भवन्तः सर्वेपि शृण्वन्ति, किं मम वचः श्रुतिः भवति वा? नैव। किमर्थं? वेदाः एव श्रुतिशब्देन उच्यन्ते इत्युक्ते तत्र श्रुतयश्च अखिलैः श्रुतेः। तत्र वक्ता रचयिता कोऽपि नास्ति, सर्वैरपि श्रुतमेव। भवन्तः पृच्छन्तु, वेदबोधकान् गुरून् पृच्छन्तु, ते वदन्ति किं मम गुरुणा एतत् पाठितं। तान् पृच्छन्तु, मम गुरुणा एतत् पाठितं। तेपि वदन्ति मम गुरुणा एतत् पाठितम्। अन्ततः गत्वा मन्त्रेषु ऋषिच्छन्दा छन्दो देवतादिकम् उच्यते खलु, तत्र ऋषिः वदति मया एतत् न रचितं किन्तु दृष्टम् इति सोऽपि वदति। दृष्टम्। ऋषिभिः अपि मन्त्राः दृष्टाः एव, न तु रचिताः। अतः अखिलैः श्रुतेः, सर्वेपि वेदान् श्रुतवन्तः, न तु केनापि तत् रचितं, तस्य रचयिता कोऽपि नास्ति। अतः अखिलैः श्रुतेः श्रुतिः इति उच्यते। आम्नायः आम्नायः इति उच्यते। आम्नायन्ते, आ सम्यक् म्नायन्ते, उच्यन्ते, प्रतिपाद्यन्ते। नाम कदाचिदपि व्यत्यासेन पाठः न भवति, एकप्रकारेणैव पाठः भवति। अस्तु, ऋग्वेदे पुरुषसूक्तमस्ति, यजुर्वेदे पुरुषसूक्तमस्ति, भिन्नभिन्नरीत्या अस्ति खलु। एकप्रकारेण कुत्र अस्ति इत्युक्ते नैव। ऋग्वेदे यत् पुरुषसूक्तमस्ति तदपि नित्यं, यजुर्वेदे यत् पुरुषसूक्तमस्ति तदपि नित्यं। कृष्णयजुर्वेदे एवमस्ति स्वरः, शुक्लयजुर्वेदे एवमस्ति अस्ति। ते सर्वेपि प्रकाराः नित्याः। अतः यावन्तः पाठाः वेदे भवन्ति, श्रीसूक्तं पश्यन्तु, एकैकः एकैकं पाठं पठति खलु। तर्हि तावन्तः सर्वेपि पाठाः नित्याः इत्येव उच्यते। तस्य मूलं किमपि भवत्येव। अनादिकालतः सा परंपरा भवति, अतः पाठक्रमे आगतः। एवं वेदाः अनादिकालतः अनन्तकालपर्यन्तम् एवमेव पठिताः, पठ्यमानाः, पठिष्यन्ते। अतः वेदानाम् इदं वैलक्षण्यं भवति इतर प्रमाणेभ्यः
अतः अस्माभिः उक्तं वेदान्तिनः वदन्ति सर्वेपि वेदाः अपौरुषेयाः पुरुषनिर्मिताः वेदाः न भवन्ति। यदि धर्म अधर्म स्वर्ग नरक पुण्य पापादि वस्तूनां पदार्थानां समर्थनाय यदि भवद्भिः पौरुषेयं वाक्यम् अंगीक्रियते तर्हि लोके निर्णयः एव कदापि न भवति। कुतः? इदानीं वयमेव पश्यामः, अस्माकं समाजे बहवः तत्र अध्यात्मनेतारः भवन्ति। तत्र एकैकः समाजगणः एकैकस्य पृष्ठतः गच्छति। किं ते वदन्ति तदनुयायिनः, एकस्य महानुभावस्य अनुयायिनः वदन्ति अस्माकं गुरुः स एव, अतः तद्वचनमेव अस्माकं प्रमाणम् इति एकः गणः वदति। अपरः गणः वदति अरे भवतः गुरुः समीचीनः नास्ति, अस्माकमेव गुरुः समीचीनः। अन्ये वदन्ति अस्माकं गुरुः, अपरे वदन्ति अस्माकं गुरुः। तर्हि सर्वत्र प्रपञ्चे धर्म अधर्म व्यवस्थापकं किं प्रमाणं भवति? किञ्चित् प्रमाणं तु आवश्यकम्। यदि पौरुषेयं वाक्यम् एव प्रमाणम् इति वदामः तर्हि क्लेशाय भवति, कस्यापि निर्णयः नास्ति। यतोहि स्वस्वगुरुः स्वस्य प्रमाणम्। परन्तु गुरुषु ऐकमत्यमस्ति वा? नास्ति। एकैकः एकैकं वदति। तर्हि सर्वेषाम् ऐकमत्यं भवेत्, सर्वैरपि अंगीकृतः कश्चित् सर्वज्ञः भवेत्, तद्वचनमेव प्रमाणम् इति सर्वे अंगीकुर्युः। किमिदं शक्यते? नैव, कदापि असंभवम् इदम्। अतः लोके धर्माधर्मादिकम् अद्यापि जागृतमस्ति, पूर्वमपि जागृतमासीत्। एवम् अनादिकालतः धर्माधर्मादिकं लोके प्रवर्तते। प्रवृत्तस्य धर्माधर्मादेः विषये किं प्रमाणम् इति प्रश्नः भवति। तदुक्तं वेदः अपौरुषेयः। अपौरुषेयं वाक्यं यदि कोऽपि न अंगीकरोति तर्हि लोके धर्माधर्मादि विषये प्रमाणमेव न भवति। धर्माधर्मादिकं न भवति चेत्, सर्वेपि अधार्मिकाः भवन्ति चेत् अद्य अयमपि कार्यक्रमः न भवति, न भवति स्म। यतोहि लोके सर्वेपि अधार्मिकाश्चेत् किं भवति? केवलं प्रबलाः एव जीवितुं शक्नुवन्ति, दुर्बलानां विनाशः भवति। अतः अद्यापि वयं जीवने स्मः इत्यत्र कारणं किम् इति चेत् धर्मः एव। तर्हि तस्य धर्मस्य विषये किं प्रमाणम् इत्युक्ते अपौरुषेयः वेदः एव प्रमाणम्। अपौरुषेय वेदः सर्वैरपि दार्शनिकैः, चार्वाकं विहाय, अपि च जैनबौद्धादयः, तान् विहाय अन्ये सर्वेपि, सांख्याः वा भवन्तु योगाः वा भवन्तु, ते सर्वेपि अङ्गीकुर्वन्ति अपौरुषेयं वेदं। तार्किकाः अपि सकर्तृकत्वं वदन्ति। अस्तु, तथापि वेदप्रामाण्यं तैः अङ्गीकृतम् इति सन्तोष्टव्यम्। एवम् अपौरुषेयः वेदः प्रमाणं भवति। तस्य वेदस्य अनेके अर्थाः भवन्ति। तत्र आपातार्थः अपि कश्चित् विद्यते, तेनैव धर्माधर्मादि आचरणं लोके प्रचलति। परन्तु मुख्यः अर्थः भवति भगवान् एव इति
आचार्यैः स्वीयग्रन्थे तत्र प्रतिपादितमस्ति। एतदुपरि अस्माकं मनसि इदानीं भवन्तः अपि शृण्वन्तः सन्ति, कथम् अपौरुषेयं किमपि वाक्यं भवितुम् अर्हति वा? अपौरुषेयं किमपि वाक्यं भवितुम् अर्हति वा इति एकः सन्देहः। अपरश्च सन्देहः भवति, वेदः नाम किम्? वेदः नाम वर्णानां समुदायः। वर्णानां अकार इकार उकार मकार इत्यादि वर्णानां समुदायः एव वेदः इति उच्यते। किं वेदः नित्यः अपौरुषेयः इति उच्यते खलु? किं वर्णाः सर्वदा भवन्ति तर्हि? यदि वर्णाः सर्वदा भवन्ति, मया उच्चरितः यः वर्णः अस्ति सः वर्णः सर्वदा भवेत्, परन्तु भवति वा? सर्वत्र भवेत्, भवति वा? न। यदा अहम् उच्चारणं करोमि तदा वर्णः श्रूयते, उच्चारणसमनन्तरं द्वितीयक्षणे तृतीयक्षणे वा सः वर्णः नास्ति। सः पृच्छति, किमुक्तम् आचार्य भवद्भिः इति पृच्छति। किमुक्तम् आचार्य इत्युक्ते, ओ भवद्भिः यदुक्तं मया तत् न श्रुतं तद्गतं पुनः वदन्तु। तर्हि वर्णानाम् उच्चारणं भवति, उच्चारणेनैव वर्णाः उत्पद्यन्ते अथवा अभिव्यज्यन्ते, तदनन्तरं पश्यामः। सः प्रश्नः अन्यः। अस्तु, इदानीं केवलम् उच्चारणकाले वर्णाः भवन्ति, अनन्तरं विनाशः भवति। एतादृशवर्णसमुदायः एव वेदः। तर्हि वेदानां नित्यत्वं कथम्? यदि वर्णाः नित्याः स्युः तर्हि वेदानां नित्यत्वं। वर्णाः एव नित्याः न भवन्ति चेत् कथं वेदानां नित्यत्वं स्यात् इति प्रश्नः भवति। अपि च एक पुरुषशक्तिं विना पुरुषनिरपेक्ष्यम् एकं वाक्यं कथं वा भवेत् इत्यपि प्रश्नः भवति। आदौ तु एतत् पश्यामः, आचार्यैः द्विधा तत्र समाधानं दत्तं। वेदवर्णाः अनित्याः इति चेदपि वर्णाः भवदुक्तरीत्या अनित्याः एव वर्णाः इति अङ्गीकुर्मः, चिन्ता नास्ति। तथापि वेदाः नित्याः इति आचार्यैः उक्तम्। कः अस्य अर्थः? वर्णाः अनित्याः सत्यम्, उच्चारणकाले वाक्यम् अस्ति, अनन्तरं वाक्यं नष्टं, तर्हि वाक्यरूपस्य वेदस्य नित्यत्वं कुत्र अस्ति भोः इति प्रश्नः भवति। आचार्याः वदन्ति अस्ति। कथं? नित्या वेदाः समस्ताश्च शाश्वताः विष्णुबुद्धिगाः इति उक्तम्। विष्णुबुद्धिगाः शाश्वताः। अस्माकं बुद्धौ इदानीम् आचार्याः वेदगुरुः शिष्यम् उपदिशति, अग्निमीळे पुरोहितम् इति। शिष्यः वदति अग्निमीळे पुरोहितम् इति। तर्हि गुरुः यदा उच्चरति तदैव शिष्यः तम् अनु उच्चरति। तर्हि गुरूच्चारणम् अनित्यं, शिष्य उच्चारणमपि अनित्यं। अतः वर्णानाम् अनित्यत्वम् अङ्गीकुर्मः, तथापि वेदः नित्यः। कथम् इत्युक्ते शाश्वताः विष्णुबुद्धिकाः। विष्णुबुद्धौ सर्वदा एकप्रकारेणैव ते तिष्ठन्ति। इदानीं वयं कथयामः, अद्यापि
वेदैश्च सर्वैरहमेव वेद्यः कस्य इदं वचनं श्रीकृष्णस्य किं श्रीकृष्णः उक्तवान् वा अहं श्रीकृष्णेन इदानीं तु नोच्यते परन्तु वयं कथयामः श्रीकृष्णस्य इदं वचनं श्रीकृष्णः किं दृश्यते इदानीं अवतार समाप्तिः जाता यदा कदा वा तर्हि तथापि वयं कथयामः भगवद्गीता भगवद्गीता भगवता गीता इयम् कथं तत् इत्युक्ते अनादिकालतः भगवता उक्तम् इति प्रसिद्धिरस्ति तत्र व्यत्यासः कोऽपि नास्ति ऊर्ध्वमूलमधशाखम् अश्वत्थं प्राहुरव्यं तथैव वदन्ति अधो ऊर्ध्वशाखं मूलम् इत्यादिकं व्यत्यासः तत्र न भवति कदापि परन्तु वेदस्य भगवद्गीतायाश्च व्यत्यासः कः इत्युक्ते भगवद्गीता श्रीकृष्णेन महाभारतयुद्धे अर्जुनाय उपदिष्टा इयम् अतः इयं भगवद्गीता इति उच्यते इति खलु तर्हि तस्य आरम्भकालः अस्ति ज्ञायते आरम्भकालः ज्ञायते द्वापरे प्लेस अपि स्थानमपि ज्ञायते कुत्र कुरुक्षेत्रे कृष्णार्जुन संवादे इत्यादिकं ज्ञायते अतः भगवद्गीतायाः आरम्भः कदा आसीत् केन तदुक्तम् इत्यादिकं वयं जानीमः परन्तु वेदस्य विषये वयं न जानीमः कदा केन आरब्धम् अस्तु विश्वामित्र ऋषिः इत्यादिकम् उच्यते खलु वसिष्ठ ऋषिः इत्यादिकम् उच्यते तदा एव आरम्भः खलु इत्युक्ते नैव सोऽपि वदति मया इदं दृष्टम् इति वदति मया इदं रचितम् इति केनापि न उच्यते अतः मन्त्रस्य द्रष्टारः ते भवन्ति न तु कर्तारः यथा इदानीम् अहं वाक्यं स्वीय बुद्ध्या अहं विरच्य अत्र कथयामि अथवा वाक्यप्रयोगं करोमि अत्र तद्वत् वेदाः न केनापि प्रयुक्ताः स्वयं न केनापि रचिताः ते प्रतिभाताः ते श्रुताः इति वेदानां वर्णानाम् अनित्यत्वेपि वेदाः नित्याः भवन्ति इति आचार्यैः वेदानां नित्यत्वं प्रतिपादितम् अपि च प्रसङ्गवशात् आचार्यः यद्यपि वर्णानां विषये चिन्तनं तथा तावता एव समापितं परन्तु आचार्याः पुनः अग्रे चिन्तयन्ति तत्र एते वर्णाः वस्तुतः किं नित्याः अनित्याः इति चर्चां कुर्वन्ति नाम वैज्ञानिकी दृष्टिः तत्र अपेक्षते वेदविज्ञानव्याख्यानमाला खलु वैज्ञानिकी अपि दृष्टिः अपेक्षते यद्यपि वेदानां नित्यत्वसमर्थनार्थम् अपौरुषेयत्वसमर्थनार्थं प्रवृत्ताः आचार्याः वर्णानां नित्यत्वं विनापि वर्णाः अनित्याः चेदपि वेदनित्यत्वस्य हानिः नास्ति इति प्रतिपादितं परन्तु आचार्याः वास्तवं किं वर्णाः नित्याः उत अनित्याः इति चिन्तयन्ति तत्र लघ्वी एका युक्तिः एव मया उच्यते पश्यन्तु इदानीं कश्चित् अक्षरं तत्र वदति किमपि अक्षरं वदति किमिति ग इति वदति ग इति तेन प्रयुक्तं चेत् अनन्तरं कश्चित् वदति ग इति किम् अनयोः गकारयोः मध्ये भेदः अस्ति वा नैव किमुक्तं मया गा तेन किमुक्तं गा एतद्वयमपि एकं वा भिन्नं वा गकारः एक एव नो चेत् अक्षराणां संख्या कथं भवति
बहवः गकाराः सन्ति लोके, बहवः अकाराः सन्ति चेत् कथं वा अक्षराणां संख्या निर्दिष्टा भवति? अतः स एव अयं गकारः इति प्रत्यभिज्ञा। प्रत्यभिज्ञा नाम एकत्र मया गकारः श्रुतः, गकारं श्रुत्वा अत्र आगतवान्, अत्रापि स एव गकारः मया श्रुतः। तदा अहं स्मरामि, ओ तेन यः गकारः प्रयुक्तः स एव गकारः अनेनापि प्रयुक्तः। सोऽयं गकारः, सः अयं, सः इति स्मरणम्, अयम् इति प्रत्यक्षं। यत्र स्मृति प्रत्यक्ष सह द्वयं भवति, स्मरणमपि भवति, तत् तत्र प्रत्यक्षमपि भवति, तत् किं प्रत्यभिज्ञा, प्रत्यभिज्ञा इति उच्यते। तदेव प्रत्यभिज्ञा इति उच्यते। अस्तु, तत् अन्यत्। तर्हि स एव अयं गकारः, तर्हि सः गकारः अन्यः न अस्मात् गकारात्, एक एव गकारः इति सर्वेषाम् अस्माकम् अनुभवः अस्ति। तर्हि तदा उच्चारणं कृतं, तत् नष्टम्, अत्र पुनः श्रुतं, स एव गकारः इति उच्यते। कथं भोः? यदि वर्णः अनित्यः, उत्पन्नः विनष्टश्च तस्मिन्नेव काले, पुनः अत्र कथं सः भवति? अतः स एव अयं गकारः इति अस्माकम् अनुभवः अस्ति भोः। आचार्याणां सिद्धान्ते इदं विशिष्टं तत्त्वं भवति, यत् अनुभवसिद्धं भवति, तत्र अन्यत् किमपि प्रमाणं न भवति। अस्माकम् अनुभवे यत् प्रतिभाति तत् सत्यमेव इति आचार्याणां सिद्धान्तः। अतः वर्णानां विषयेपि स एव अयं गकारः, तेन यत् प्रयुक्तम् अयमेव गकारः अनेनापि प्रयुक्तः इति अस्माकम् अनुभवः, निस्सन्दिग्धः अनुभवः, अबाधितः अनुभवः अस्ति। अतः वर्णाः नित्य, इतोपि अन्याः अपि युक्तयः प्रयुक्ताः, संक्षेपरूपेण एका युक्तिः मया प्रदर्शिता। एवम् आचार्यैः यद्यपि तत्र तत्त्वनिर्धारणे तस्य आवश्यकता नास्ति, परन्तु वास्तवं किम् इति तत्र आचार्याः चिन्तयन्ति। एवं वर्णानां नित्यत्वमपि ते समर्थयन्ति। यदि वर्णाः नित्याः भवन्ति तर्हि वेदाः नित्याः। अद्यत्वे मोबैल् मध्ये अमेरिका देशे सः भाषणं करोति, अत्र मोबैल् मध्ये झटिति आगच्छति। कथम् आगच्छन्ति एते वर्णाः? न केवलं वर्णः, रूपमपि आगच्छति, चित्रमपि दृश्यते खलु, शब्दः अपि आगच्छति, प्रकाशः अपि आगच्छति, रूपमपि आगच्छति। कथम् एतत् सर्वं? तर्हि अव्यक्तरूपेण किमपि चलति। तत्र वर्णानां विषये वयं वक्तुं न शक्नुमः, यतोहि तत् वर्णाः न दृश्यन्ते, रूपिद्रव्यं न भवति, तत् अमूर्तद्रव्यं भवति। अतः तद्विषये निर्णयं कर्तुं वयं न शक्नुमः। अनुभवः एव तत्र प्रमाणं भवति। स एव अयं गकारः इत्यादि अनुभवः। अतः वर्णाः नित्याश्चेत् वेदाः अपि नित्याः भवन्त्येव इति तैः साधितम्। अपि च वाक्यम् एकं पुरुष अप्रयुक्तम् इत्यत्र कथम् एतद् युज्यते इत्युक्ते, अरे लोके विचित्राः विलक्षणाश्च कथाः बह्व्यः सन्ति, न केवलं वेदः। उत्ताना वै देवगवा वहन्ति, देवगावः सन्ति खलु, पद्भ्यां न गच्छन्ति, पादाः उपरि भवन्ति, परन्तु गच्छति। कथम्? एवं वर्णनं विद्यते। तर्हि उत्ताना वै देवगवाः वहन्ति इति, देवगवां गमनं तावत् पादेन न भवति, अन्यथैव पादान् उपरि कृत्वा ते गच्छन्ति इति वर्णनम् अस्ति। तर्हि तत् विलक्षणं भवति।
विलक्षणं व्यवहारः भवति। अतः अस्ति चेत्, प्रमाणमस्ति चेत्, वस्तु विद्यते चेत् अङ्गीकारे कः क्लेशः? अङ्गीकर्तव्यमेव। तत्र अन्या गतिः नास्त्येव। तदेव वस्तु विद्यते इत्यत्रैव प्रमाणं। वस्तु कथं विद्यते? वेदाः श्रुताः, वेदाः विद्यन्ते सर्वदा, विष्णुबुद्धौ सर्वदा नित्यरूपेण विद्यन्ते, ते एव सर्गे सर्गे अमुना एव उद्गीर्यन्ते। यथा चेतनसर्जनं भवति प्रतिसर्गं, तद्वत् वेदानामपि उपदेशः क्रियते भगवता। यथा चेतनानां नित्यत्वमस्ति, यथा चेतनानां प्रतिसर्गं सृष्टिरस्ति, तद्वत् वेदानामपि। चेतनेषु विकारः अस्ति, परन्तु वेदेषु विकारः नास्ति इति। एवं वेदानां नित्यत्वम् अपौरुषेयत्वं तादृशवेदमुख्यप्रतिपाद्यः भगवान् विष्णुरेव, परं ब्रह्म एव इति आचार्याणां सिद्धान्तः इति। एतावदुक्त्वा अहं विरमामि। एतादृशम् अवकाशं कल्पितवन्तः आचार्याः अस्माकं नीलकण्ठं महाभागाः, तेभ्यः तथा महर्षि सान्दीपनी वेदविद्याप्रतिष्ठानस्य कुलसचिवाः सचिवाः भवन्ति जड्डिपाल् महाभागाः, एवम् अन्ये अस्माकं सुब्रह्मण्य महाभागाः सन्ति, श्रीकान्त जोशी महाभागाः सन्ति। सर्वेषां कृते हार्दानि अभिनन्दनानि, धन्यवादाः वितीर्य विरमामि। नमस्कारः। ये सन्देहाः सन्ति चेत् नमांसि भूयांसि आचार्याः नारायण पूजारी महोदय। पृच्छन्तु। मम एका जिज्ञासा। मध्वाचार्याणां मतानुसारं भवन्तः वेदानां स्वरूपं प्रपञ्चीकृतवन्तः एतावत्पर्यन्तं। किं मध्वाचार्याः सर्वेषां वेदानां भाष्यम् अलिखन् उत? नैव नैव, केवलम् आद्य 40 सूक्तानामेव भाष्यम् आचार्यैः लिखितमस्ति। कस्य वेदस्य महोदय? ऋग्वेदभाष्यं। ऋग्वेदस्य प्रथम 40 सूक्तानामेव तत्र व्याख्यानम् उपलभ्यते आचार्याणां, परन्तु उपनिषदां व्याख्यानं तु सर्वथा कृतमेव आचार्यैः। एवं तत्र ब्रह्मसूत्रभाष्येपि मन्त्राः केचन व्याख्याताः सन्ति आचार्यैः। नाम कश्चन वेदव्याख्याने मार्गः आचार्यैः प्रदर्शितः। अनन्तरम् आचार्यैः खण्डार्थनिर्णयः अथवा कर्मनिर्णयः इति उच्यते। तत्र याजुषां मन्त्राणां व्याख्यानमपि विद्यते। नमस्ते आचार्य। अन्ये प्रश्नाः? प्रणमामि महोदय। नमो नमः महोदय। भगवान् एव अस्माकं कारयिता वर्तते। यत्किमपि वयं कर्म कुर्मः तत् भगवान् एव कारयिता। तर्हि फलं वयं कुतः अनुभवामः?